तृतीयः श्लोकः अस्ति। वाक्यार्थश्च विचार्यतां श्रुतिशिरः पक्षः समाश्रीयताम् दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम् ब्रह्मास्मीति विभाव्यतामहरहर्गर्वः परित्यज्यताम् देहेऽहं मतिरुच्यतां बुधजनैर्वादः परित्यज्यताम्। अतः एतस्मिन् श्लोके उपनिषत् वाक्यानि भवन्ति। यानि वाक्यानि ब्रह्म प्रतिपादनं कुर्वन्ति। अर्थात् उदाहरणं यथा महावाक्यम् अस्ति तत्त्वमसि, तर्हि तत् इति एकं पदं, त्वम् इति एकं पदम्, असि इति क्रियापदम्। तथैव अहं ब्रह्मास्मि, तर्हि अहम् इति एकं पदं, ब्रह्म इति एकं पदम्, अस्मि इति क्रियापदम्। एवं प्रतिवेदमपि महावाक्यानि भवन्ति। पुनः महावाक्यस्य अर्थं प्रतिपादयन्ति तादृशानि अपि यानि वाक्यानि सन्ति तानि अपि महावाक्यानि इत्येव उच्यन्ते। महावाक्यस्य अर्थः एवं नास्ति बहुदीर्घं वाक्यं, पूर्णविरामरहितं वाक्यं। महावाक्यस्य अर्थः अस्ति जीव, आत्मा तथा च परमात्मा, अर्थात जीवः ईश्वरः द्वयोः अभेदं सूचयति, अभिन्नतां सूचयति। अर्थात ब्रह्म परमात्मा एव ईश्वर रूपेण अस्ति, ब्रह्म परमात्मा एव जीव रूपेण अपि अस्ति। एवं अर्थं यस्मात् वाक्यात् बुध्यते तद् वाक्यम् उच्यते महावाक्यम्। महावाक्यस्य अर्थः एवं नास्ति यत् बहु बृहद् वाक्यं किमपि अस्ति तद् महावाक्यमिति। एवं एतमेव अर्थं यानि वाक्यानि बोधयन्ति तानि वाक्यानि अपि महावाक्यम् इत्येव उच्यन्ते। अतः अत्र किमस्ति, वाक्यार्थश्च विचार्यताम्, अर्थात् यानि महावाक्यानि सन्ति तेषां विचारः करणीयः। पुनः तेषां विचारसमये किंचित विचारे भिन्नता अपि आगच्छति। जीवः इत्युक्ते अल्पज्ञः, ईश्वरः तु सर्वज्ञः अस्ति। जीवस्य सामर्थ्यम् अल्पम् अस्ति, ईश्वरस्य सामर्थ्यं बहुएव अधिकम् अस्ति। अर्थात ईश्वरः अल्पशक्तिमान् अस्ति, जीवः ईश्वरः सर्वशक्तिमान् अस्ति, जीवः अल्पशक्तिमान् अस्ति। जीवः एकस्मिन् स्थाने अस्ति, ईश्वरः सर्वव्यापकः अस्ति, सर्वत्र अस्ति। अतः जीवः परिच्छिन्नः इति उच्यते, लिमिटेड अस्ति। ईश्वरः अपरिच्छिन्नः अस्ति, लिमिटलेस अस्ति, सर्वव्यापकः अस्ति। ईश्वरः जीवः द्वयोः मध्ये एकमपि अंशं पश्यामः चेत् समानता नास्ति। जीवः सुखं दुःखम् अनुभवति, ईश्वरः सुखस्य सागरः अस्ति, आनन्दसागरः अस्ति। जीवस्य कृते किमपि प्राप्तव्यं चेत् श्रमः करणीयः, ईश्वरस्य कृते श्रमः नास्ति। ईश्वरः जीवः यत् किमपि करोति तस्य कर्मणां फलं ईश्वरः ददाति, कर्माध्यक्षः अस्ति, जीवः कर्मकर्ता अस्ति। एवं चेत् कुत्र समानता भवितुमर्हति जीवस्य ईश्वरस्य द्वयोः मध्ये इति अस्माकं मनसि सदा सर्वदा विरोधः उत्पद्यते, अनुभवः एवमस्ति। परन्तु शास्त्राणि
तथा वदन्ति शास्त्राणि वदन्ति यत् जीवः ईश्वरः द्वौ अपि ब्रह्म एव, समानौ एव, द्वयोः मध्ये भेदः नास्ति। भेदः अस्ति चेत् उपाधिस्तरे भेदः अस्ति इति ज्ञातव्यं भवति। एवं यदा अस्माकं मनसि विपरीत भावना आगच्छति तदा किंचित युक्ति द्वारा, तर्क द्वारा, न्याय द्वारा तत् ज्ञातव्यं भवति। सापि एका प्रक्रिया अस्ति, शास्त्र प्रक्रिया अस्ति। अतः तद् कृत्वापि किमस्ति, श्रुतिशिरः पक्षः समाश्रियताम्। श्रुतिशिरः अर्थात् वेदांत, वेदांतम उपनिषद यत् वदति। श्रुतिः इत्युक्ते वेदः, वेदस्य शिरः मस्तकम् इत्युक्ते वेदांतं मुख्यभागः। अतः तत्र वेदांत भागे, कृपया स्वयमेव म्यूट कुर्वन्ति चेत् मया करणीयं न भवति। वेदांत भागः अस्ति, वेदांत पक्षः अस्ति, तस्य पक्षस्य स्वीकृतिः करणीया। इत्युक्ते शास्त्रेषु यदुच्यते आचार्यः अपि तदेव वदति, तदेव पाठयन् भवति। आचार्यः गुरुः यत् वदति तत् अस्माकम् अनुभवे कथम् आगच्छेत् तदर्थम् अस्माभिः चिन्तनं करणीयं भवति, प्रयासः करणीयः भवति। अतः अत्र किञ्चित् शास्त्रदृष्ट्या वयं विचारं कुर्मः। वाक्यानां यदा विचारं कुर्मः तदा प्रतिशब्दं कश्चन अर्थः भवति। सः अर्थः अन्य शब्देन सह युज्यते। यथा एकस्मिन् वाक्ये तदेव अस्ति शब्दशक्तिः इति उच्यते। तस्मात् एव शाब्दबोधः भवति, शब्दबोधः भवति। शब्दं शब्दं कृत्वा वाक्यं भवति। अतः प्रतिशब्दं सर्वेषां शब्दानां मध्ये परस्परं सम्बन्धः भवति। तस्य सम्बन्धस्य आधारेण वाक्यस्य अर्थः भवति। उदाहरणं यथा बालकः फलं खादति इति शब्दत्रयं वदामः, तर्हि बालकः इति एकं पदं, बालकः इति एकं पदं कस्यचित् बालकस्य अर्थं बोधयति। तथैव फलम् इति वदामः चेत् फलम् इति एकः शब्दः, एकं पदं, तदपि फल इत्यस्मिन् विषये शब्दबोधं कारयति। अनन्तरं खादति इति क्रियापदं क्रियायाः बोधं कारयति। परन्तु बालकः इति प्रथमा विभक्तिः, फलम् इति द्वितीया विभक्तिः, खादति इति क्रियापदं प्रथमपुरुषे एकवचने। एवं चेत् सर्वेषाम् इदानीं परस्परं सम्बन्धः भवति। कारक, कारकेषु प्रथमा कर्ताकारकम्, अनन्तरं कर्मकारकं। कर्मकारकं कर्म सूचयति, कर्ताकारकं कर्तृत्वं सूचयति, क्रियाकारकं क्रियां सूचयति। एवं परस्परं शब्दे सर्वेपि शब्दाः, सर्वाणि पदानि मिलित्वा एकम् अर्थं बोधयन्ति, कश्चन बालकः फलं खादन् अस्ति इति। एवमस्ति परस्परं शब्दानां मध्ये सम्बन्धः। तथैव अत्रापि अस्ति तत्त्वमसि इति। तत् त्वम् असि। तत् इत्युक्ते किं, त्वम् इत्युक्ते किं,
शब्दद्वयमपि समान विभक्तिकम् अस्ति। प्रथमा विभक्तौ एकवचने तत् अपि त्वमपि असि इति क्रियापदं त्वम् इत्यस्य कृते अस्ति यथा मध्यमपुरुषे एकवचने। अतः तत्त्वमसि इति यदा विचारं कुर्मः तदा तत् इत्युक्ते परमात्मा, त्वम् इत्युक्ते आत्मा जीवः, परमात्मा ईश्वरः। त्वम् ईश्वरः असि अर्थात ईश्वरः कः? ईश्वरः ब्रह्म, अतः त्वं ब्रह्म असि। सः एव बोधः प्राप्तव्यः, परन्तु द्वयोः मध्ये महान् भेदः यथा मया उक्तम्। एकस्मिन् अल्पज्ञता, एकस्मिन् सर्वज्ञता, एकः परिच्छिन्नः, एकः अपरिच्छिन्नः, एकः सर्वव्यापकः, एकः एकस्मिन् परिच्छिन्नावस्थायाम् अस्ति, एकः सर्वशक्तिमान्, एकः अल्पशक्तिमान्, एकः सुखी दुखी कर्ता भोक्ता, एकः सुखसागरः आनन्दसागरः कर्मफलदाता। द्वयोः मध्ये महदन्तरम् अस्ति। अतः त्वं तत् कथं भवितुम् अर्हति? तदा एतस्मिन् विषये शास्त्रविचारः भवति। अत्र शास्त्रेषु वाक्यानां त्रिधा अर्थः स्वीक्रियते अथवा त्रिधा वाक्यप्रयोगः भवति। एकः वाक्यप्रयोगः अस्ति अभिधा। अभिधा इत्युक्ते कथनं, तत्र यथा अस्ति यथा अस्ति तथैव कथनम् अस्ति। उदाहरणं यथा श्रीरामः, सीतापति श्रीरामः अयोध्यायाः राजा। अत्र सामान्यमेव अस्ति, सीतायाः पतिः अस्ति, अयोध्यायाः राजा अस्ति, श्रीरामः अस्ति। अत्र अर्थबोधे कुत्रापि काठिन्यं नास्ति। अतः सामान्यतः कथनमेव अस्ति अभिधा। परन्तु कुत्रचित् वाक्यं किञ्चित् भिन्नरीत्या उच्यते। यथा कश्चन एकः कृषकायः पुरुषः आगच्छति, अनन्तरं कटाक्षेण वयं वदामः पश्यतु महाराज भीमसेनः आगच्छन् अस्ति। अर्थात कृषकाय पुरुषः स्वात्मानं बहु बलवान् इति चिन्तयति, जनाः तस्य उपहासं कुर्वन्ति। अतः उपहासेन कटाक्षेन व्यङ्ग्येन वदन्ति, तदस्ति व्यञ्जन। यद्यपि तदपि अर्थमेव व्यञ्जते, परन्तु व्यञ्जन इति उच्यते। इतोपि कानिचन वाक्यानि तथा भवन्ति यत् व्यङ्ग्यं नास्ति, परन्तु सहजतया अर्थबोधः न भवति। तदानीं तत्र लक्षणा करणीया भवति। लक्षणा इत्युक्ते तद्वारा मुख्यः अपेक्षितः अर्थः लक्ष्यते। अतः यया लक्ष्यते सा लक्षणा इति उच्यते। अत्र एकैकं वयं क्रमशः पश्यामः। उदाहरणं यथा लक्षणासु एका लक्षणा अस्ति जहत् लक्षणा। जहत्, जह धातु अस्ति त्यागे, जहत् लक्षणा इत्युक्ते त्यागलक्षणा। एकस्य कस्यचित् भागस्य त्यागः करणीयः, पुनः अपेक्षितम् अर्थं प्राप्तुं तत्समानं कस्यचित् अन्यस्य शब्दस्य स्वीकृतिः। उदाहरणं यथा अत्र दत्तमस्ति गंगायां घोषः। अहं गंगातटे अस्मि, कोऽपि मां पृच्छति भवतः कुटीरं कुत्र अस्ति, अहं वदामि तत्र अग्रे गच्छतु, तत्र समीपे एव गंगायां मम कुटीरम् अस्ति। गंगायां कुटीरं घोषः, घोषः इत्युक्ते कुटीरं, गंगायां कुटीरं गृहं वा कथं भवितुम् अर्हति? गंगायां तु प्रवाहः अस्ति, गंगा प्रवहति, प्रवाहे स्थिरं तु नौका अपि तत्र स्थातुं न शक्नोति।
एवं चेत् गृहं कथं स्थातुं शक्यते? अर्थात् गंगायाः मध्ये, गंगा प्रवाहे गृहं वा कुटीरं वा न संभवति। तर्हि किं वाक्यस्य अर्थः एव नास्ति? वाक्यस्य अर्थः तु अस्ति। उदाहरणम्, अन्यानि उदाहरणानि पश्यामः। कोऽपि एड्रेस् पृच्छति, अनन्तरं वयं वदामः भवन्तः हरिद्वारम् आगच्छतु, अथवा विमानेन देहरादून् पर्यन्तम् आगच्छतु, देहरादूनतः एकं टैक्सी स्वीकृत्य उत्तरकाशीम् आगच्छतु, उत्तरकाशीतः गंगोत्री मार्गे 15 किलोमीटर अनन्तरं गंगोत्री मार्गे मम आश्रमः अस्ति। गंगोत्री मार्गे आश्रमः अस्ति चेत् वाहनं कथं गच्छेत्? गंगोत्री मार्गे आश्रमः अस्ति इत्युक्ते मार्गपार्श्वे, न तु मार्गे। अतः मार्गमध्ये इति अर्थं त्यक्त्वा मार्गपार्श्वे इति अर्थः स्वीकरणीयः भवति। तथैव अत्रापि अस्ति, गंगायां घोषः, गंगा प्रवाहे घोषः न संभवति, अतः गंगा तटे घोषः इति अर्थः स्वीकरणीयः। अत्र गंगायाम् इति प्रवाहः यः अर्थः अस्ति, तस्य अर्थस्य त्यागं कृत्वा गंगायाः तटे इति अर्थः स्वीकृतः। अतः एकस्य अंशस्य त्यागं कृत्वा अपरस्य एकस्य अंशस्य स्वीकारः अस्ति, स्वीकृतिः अस्ति। अतः गंगायां घोषः इति अर्थः तत्र प्राप्यते। तदस्ति जहत् लक्षण। जहत् इत्युक्ते कस्यचित् एकस्य भागस्य त्यागः करणीयः, अनन्तरम् अपरस्य भागस्य स्वीकृतिः अस्ति। एवम् अन्यदपि एकम् उदाहरणम् अस्ति। यथा रेस् कोर्स् इत्यादि स्थानेषु अश्वक्रीडा, अश्वधावन क्रीडाः भवन्ति। अश्वाः धावन्ति, भिन्न भिन्न वर्णीयाः। कृष्णवर्णीयः अश्वः अस्ति, श्वेतवर्णीयः अश्वः अस्ति, रक्तवर्णीयः अश्वः अस्ति। अतः कस्यचित् श्वेतवर्णीयः अश्वः अस्ति, कस्यचित् रक्तवर्णीयः इति सर्वेषां भिन्न भिन्नं। तत्र कश्चन श्वेतवर्णीयः अश्वः अग्रे वेगेन गच्छति। जनाः किं वदति? पश्यतु पश्यतु, श्वेतः धावति, श्वेतः धावति, श्वेतो धावति, श्वेतो धावति। श्वेतः कथं धावति? श्वेतः तु वर्णः अस्ति। वर्णः स्वयमेव स्वतन्त्रतया धावनं कर्तुं न शक्नोति। कुत्रचित् वर्णः भवति, आधारं स्वीकृत्य एव वर्णस्य धावनं संभवति। अतः श्वेतः धावति इति उक्ते चेत् श्वेतः वर्णः इति यदा श्वेतवर्णयुक्तः इति अर्थः स्वीकरणीयः। अतः अत्र श्वेतः इति पदस्य त्यागः अपि न करणीयः। यथा गंगायां घोषः, तर्हि प्रवाहः इत्यर्थस्य त्यागः आसीत्, तथा अत्र श्वेतः इत्यस्य अर्थस्य त्यागः नास्ति। तो श्वेतः इति अर्थस्य त्यागः न करणीयः, परन्तु तेन सह श्वेतवर्णीयः अश्वः इति अर्थः स्वीकरणीयः। अतः अत्र अजहत् लक्षणम् अस्ति, अर्थात् त्यागम् अकृत्वा। पूर्वलक्षणायां त्यागं कृत्वा अन्यः अर्थः कश्चन स्वीकृतः आसीत्, अत्र त्यागम् अकृत्वा अन्यः कश्चन अर्थः एकः स्वीकृतः। श्वेतः धावति इत्युक्ते श्वेतवर्णयुक्तः श्वेतवर्णीयः अश्वः धावति इत्यर्थः। एवं सामान्यकथनेन अर्थस्य बोधः न भवति, तदा लक्षणा करणीया भवति। लक्षणा कृता अजहत् लक्षण। एवं लक्षणद्वयम् अभवत्, जहत् लक्षण, अजहत् लक्षण। इतोपि अन्यदेकम् उदाहरणमस्ति। सोऽयं देवदत्तः, अर्थात् सः अयं देवदत्तः। सः अयं देवदत्तः इत्युक्ते
यदा बाल्यकाले विद्याभ्यासं करोमि स्म तदा कश्चन एकः बालकः साइकल यानेन आगच्छति स्म। कृषकायः, गौरवर्णः, मधुरं वदति स्म। सदा सर्वदा भयभीतः इव तिष्ठति स्म। बहु अल्पं वदति स्म। तादृशः एकः देवदत्तः कक्षायाम् आसीत्। करांशुकं पादांशुकं धरति स्म। इदानीं 40 वर्षाणाम् अनन्तरं विदेशे मया दृष्टः एकः देवदत्तः। सः एकम् एम्पायर एव चालयति। बृहत् तस्य उद्योगः। कति जनाः कार्यं कुर्वन्ति। करांशुकस्य पादांशुकस्य स्थाने पैंट शर्ट इत्यादि धृतवान् अस्ति। कृष्णकेशः आसीत्, इदानीं श्वेतकेशी अस्ति। शरीरमपि स्थूलमस्ति। पूर्वं भययुक्तं सम्भाषणं करोति स्म, इदानीं निर्भयेन भाषणं करोति, आदेशं ददाति। तदानीं श्मश्रुः नासीत्, इदानीं श्मश्रुः अस्ति। एवं पश्यामः चेत् मुखं किंचित् परिचितमिव दृश्यते, परन्तु रूपं संपूर्णतः परिवर्तितम् अस्ति। अन्ततो गत्वा बहु विचारेण ज्ञातं, यदा द्वयोः मध्ये वार्तालापः अभवत्, चर्चायाः अन्ते ज्ञातम्, अरे एषः तु सः एव देवदत्तः अस्ति। सः देवदत्तः, सः इत्युक्ते बाल्यकाले यादृशः आसीत् सः, अयम् इत्युक्ते एतस्मिन् समये 40 वर्षाणाम् अनन्तरम् अस्ति एषः। सः एषः सः अर्थात् तत्काल तद्देश विशिष्टः देवदत्तः तस्मिन् काले एतादृशः आसीत्। अयम् इत्युक्ते एतत् काल एतत् देश विशिष्टः देवदत्तः। इदानीं वाक्यं पश्यतु। तत्काल इत्युक्ते बाल्यकालस्य स्वरूपं, गुणाः, लक्षणानि। एतत् कालः इत्युक्ते 40 वर्षाणाम् अनन्तरं गुणाः, स्वरूपं, लक्षणानि, द्वयोः मध्ये भेदः अस्ति, विरुद्धमस्ति। अतः विरुद्धांशस्य त्यागं कुर्मः। तस्मिन् काले ये अंशाः आसन्, एतस्मिन् काले ते अंशाः न सन्ति। एतस्मिन् काले ये अंशाः सन्ति, तस्मिन् काले न आसन्। तान् अंशान् निष्कासयामः। तदा अन्ते किं शिष्यते? देवदत्तः। देवदत्तः इति समानः अंशः अस्ति। तत्काल तद्देश विशिष्ट देवदत्तः, एतत्काल एतद्देश विशिष्टः देवदत्तः। द्वयोः मध्ये सः एतस्मिन् अर्थे देवदत्तः, अयम् अपि एतस्मिन् अर्थे देवदत्तः एव। अतः देवदत्तः समानांशः अस्ति। तत्काल तद्देश विशिष्टः, एतत्काल एतद्देश विशिष्टः। विरुद्धांशः अस्ति। विरुद्धांशस्य निष्कासनं कुर्मः। समानांशं स्वीकृत्य इज इक्वल टू देवदत्तः। एवं देवदत्तः इति अर्थस्य ज्ञानं भवति। एतदस्ति भाग त्याग लक्षण, जहत अजहत लक्षण। अर्थात विरुद्धांशस्य त्यागः, समानांशस्य स्वीकारः। एवं कुर्मः चेत् एकस्य भागस्य विरुद्धांशस्य त्यागः, अपरस्य भागस्य समानांशस्य स्वीकृतिः। विरुद्धांश त्यागेन समानांश स्वीकृत्य एव अर्थबोधः भवति। अतः एतस्य अर्थः स्पष्टः भवति, अयं देवदत्तः इति। एषा एव प्रक्रिया तत्त्वमसि इत्यपि द्रष्टव्यं। यथा दृष्टान्तं सोऽयं देवदत्तः, तथैव दार्ष्टान्तमपि अस्ति।
तत्त्वमसि, अतः तत्त्वमसि विषयेपि एवमेव विचारं कुर्मः। तत् इत्युक्ते परमात्मा ईश्वरः, त्वम् इत्युक्ते आत्मा जीवः, असि इत्युक्ते क्रियापदमस्ति, जीवेश्वरयोः ऐक्यं दर्शयति। अस्तु, तत् एतस्य लक्षणं किमस्ति? तत् इत्युक्ते सर्वव्यापकः, सर्वज्ञः, सर्वशक्तिमान्, माया विशिष्ट चैतन्यम् ईश्वरः। तत् एतस्य अर्थः कः? ईश्वरः। कीदृशः ईश्वरः? सर्वव्यापकः, सर्वज्ञः, सर्वशक्तिमान्, माया विशिष्ट चैतन्यम् ईश्वरः। तत्पदस्य अर्थः अभवत् त्वम् इत्युक्ते किम्? त्वम् इत्युक्ते परिच्छिन्नः, अल्पज्ञः, अल्पशक्तिमान्, अंतःकरणोपहितं चैतन्यम्। अल्पशक्तिमान् इत्यत्र नकारः अर्धः अस्ति, अत्र दोषेण पूर्ण नकारः अस्ति। परिच्छिन्नः, अल्पज्ञः, अल्पशक्तिमान्, अंतःकरणोपहितं चैतन्यं जीवः इति त्वं पदार्थस्य अर्थः अस्ति। त्वं पदस्य अत्र माया विशिष्ट चैतन्यम् ईश्वरः, अंतःकरणोपहितं चैतन्यं जीवः, अथवा मायोपाधि, मायोपाधिकं, माया विशिष्टम अथवा मायोपाधिकं समानः अर्थः अस्ति। अंतःकरणोपहितम अथवा अविद्योपाधिकं समानः अर्थः अस्ति। अविद्या उपाधिः यस्य तत् अविद्योपाधिकम्। अंतःकरण उपहितम अर्थात अंतःकरणम उपाधिः यस्य तत् अंतःकरणोपहितम्। तद्वत् मायोपाधिकं, माया उपाधिः यस्य तत् मायोपाधिकं। तो माया, माया द्वारा, मायया विशिष्टः यः अथवा विशिष्टं यत्, माया द्वारा उपहितं यत् तद् माया विशिष्टं, मायोपाधिकम्। एवं भिन्न भिन्न रीत्या उच्यते। अत्र अर्थः ग्रहीतव्यः, तात्पर्यं ग्रहीतव्यमस्ति। सर्वव्यापकः ईश्वरस्य लक्षणे किमस्ति? सर्वव्यापकत्वं, जीवे परिच्छिन्नत्वं। द्वयोः मध्ये विरोधः अस्ति। ईश्वरः सर्वज्ञः, ईश्वरे सर्वज्ञत्वं, जीवे अल्पज्ञत्वम्, अत्रापि विरोधः अस्ति। ईश्वरे सर्वशक्तिमत्वं, जीवे अल्पशक्तिमत्वम्, अत्रापि विरोधः अस्ति। ईश्वरः माया विशिष्टं, जीवः अविद्या विशिष्टम्, अंतःकरणोपहितम्, अत्रापि भेदः अस्ति। अतः चैतन्यं, माया विशिष्ट चैतन्यं, चैतन्यं अंतःकरणोपहितं चैतन्यं, चैतन्यं चैतन्यम् इति समानमस्ति। चैतन्यम् इत्युक्ते ब्रह्म। ईश्वरः उपाधि दृष्ट्या ईश्वरः उक्तः, अत्र अविद्या उपाधि दृष्ट्या जीवः उक्तः। अतः ईश्वरत्वं जीवत्वम् इत्यत्र अत्रापि भेदः अस्ति। अत्र विरुद्धांशं पश्यामः चेत् सर्वव्यापकत्वं, परिच्छिन्नत्वं निष्कासयतु, सर्वज्ञत्वम्, अल्पज्ञत्वं निष्कासयतु, सर्वशक्तिमत्वम्, अल्पशक्तिमत्वं निष्कासयतु, माया विशिष्टत्वम्, अंतःकरणोपहितत्वं निष्कासयतु। चैतन्यं, चैतन्यं समानांशः अस्ति, स्वीकुर्मः। ईश्वरः, जीवः विरुद्धांशः अस्ति, निष्कासयामः। अन्ततो गत्वा किं सर्वं विरुद्धांशं माइनस् कुर्मः चेत् किं तिष्ठति? चैतन्यम्। अर्थात् जीवः अपि चैतन्यं, चैतन्यम् इत्युक्ते ब्रह्म। ईश्वरः अपि चैतन्यं। चैतन्यं चैतन्यं भिन्नं भिन्नं भवितुं नार्हति। यतः एकमेवाद्वितीयम् इति उच्यते। ब्रह्म एकं सद्विप्रा बहुधा वदन्ति, ब्रह्म तु एकमेव अस्ति। चैतन्यं
एकमेव अस्ति तर्हि जीवरूप चैतन्यम् इति भिन्नं भवितुं नार्हति। अतः तात्पर्येण अत्र भागत्याग लक्षण द्वारा जहत अजहत लक्षण द्वारा एतत् स्पष्टं भवति भेदः उपाधिस्तरे अस्ति। उपाधिं निष्कासयामः चेत् भेदः निर्गच्छति। उदाहरणं यथा गजः इति एकः प्राणी, शुनकः इति एकः प्राणी। गजे ईश्वरः अस्ति, शुनके अपि ईश्वरः अस्ति। ईश्वरः उभयत्रपि अस्ति, तथापि गज ईश्वरयोः मध्ये भेदः अस्ति वा नास्ति? गजस्य शरीरं गजस्य शक्तिः, शुनकस्य शरीरं शुनकस्य शक्तिः, द्वयोः मध्ये भेदः अस्ति। एकः एव ईश्वरः उभयत्र वर्तते, तथापि किमर्थं द्वयोः मध्ये भेदः? भेदः अस्ति उपाधि दृष्ट्या। गजस्य शरीरमेव उपाधि अस्ति, गजस्य उपाधिः भिन्नः, अनन्तरं शुनकस्य उपाधिः भिन्नः इति कारणात् द्वयोः मध्ये उपाधि दृष्ट्या ऐक्यं कदापि न संभवति, परन्तु ईश्वरांश दृष्ट्या समानमस्ति, द्वयोर्मध्ये भेदः नास्ति। एवमेव उपाधिं यदा वयं निष्कासयामः, ब्रह्ममात्रं यदा स्वीकुर्मः, तदा जीवस्य मध्ये अनन्तरम् ईश्वरस्य मध्ये द्वयोर्मध्ये कोऽपि भेदः नास्ति। भेदः उपाधिं स्वीकृत्य अस्ति। अतः आत्मस्वरूपं यदा वयम् अवगच्छामः, आत्मबोधः यदा भवति, अहं साक्षात् परब्रह्म परमात्मा एव अहमस्मि, अहं मम शरीरं स्वीकृत्य एव शरीरस्य धर्मान् स्वीकृत्य एव सुखी दुःखी इति अनुभवामि। सुखं दुःखं कष्टं न्यूनता अल्पज्ञता इत्यादिकं सर्वं तु शरीरे इन्द्रियेषु अंतःकरणेषु अस्ति। अहं तु इन्द्रियरहितः इन्द्रियभिन्नः अस्मि, शरीरभिन्नः अहम् अस्मि, शरीरमहं नास्मि। यथा एकस्मिन् दिने मया उक्तं, यस्य कृते वयम् एतत् मम इति वक्तुं शक्नुमः, सः अहं भवितुं न शक्नोमि। उदाहरणं यथा मम कारयानं वदामश्चेत् अहं कारयानं नास्मि, कारयानं मम अस्ति, कारयानं मम कृते अस्ति, न तु अहं स्वयं कारयानं। मम गृहं, तदा अहं गृहं नास्मि। एवमेव मम मित्रं, तर्हि मित्रं भिन्नम्, अहं भिन्नः। तथैव मम हस्तः, अर्थात् हस्तः अहं नास्मि, हस्तस्य कृते अहं मम इति वक्तुं शक्नोमि चेत् अहं हस्तात् पृथक् अस्मि। मम शरीरं, मम नेत्रं, तथैव मम मनः, मम बुद्धिः, एतेषां सर्वेषां कृते वयं मम इति पदस्य उपयोगं कुर्मः। पुनः मम इति प्रयोगस्य यदा उपयोगं कुर्मः, तदा एते सर्वे मम गोचराः भवन्ति, विषयाः भवन्ति। एतान् सर्वान् अहम् अनुभवितुं शक्नोमि, ज्ञातुं शक्नोमि। अर्थात् यस्य अनुभवम् अहं कर्तुं शक्नोमि पृथक्त्वेन, एवं तदाहं भवितुं न अर्हामि। अतः एवं यदा ज्ञातं भवति, तदा आत्मा चैतन्यम् एव ब्रह्म इति सदा सर्वदा स्मरणीयम्। चैतन्यम् इत्युक्ते ब्रह्म, ब्रह्म इत्युक्ते आत्मा, आत्मा इत्युक्ते अहम्। अतः चैतन्यम् इत्युक्ते अहम् इति सदा सर्वदा स्मरणीयम्। एवं यदा वयं स्वस्य मुख्यमर्थम् अहं कः इति अवगच्छामः, तदा एव आनंदस्वरूपं ज्ञानस्वरूपं यत् मम अस्ति तत् सदा सर्वदा तिष्ठति। अतः तस्मिन्
कदापि अल्पता नास्ति, न्यूनता नास्ति, तत्र किमपि आनेतव्यं नास्ति, तत्र किमपि स्थापनीयं नास्ति, ततः किमपि निष्कासनीयं नास्ति। तदेव मम स्वरूपम् अस्ति। एवं उपाधि दृष्ट्या यदा विचारं कुर्मः तदा कदापि ऐक्यं भवितुं नार्हति। अतः स्थूल सूक्ष्म शरीराभिमानी त्वं पदवाच्योऽर्थः। त्वं तत्त्वम् असि इत्यत्र त्वम् इति पदस्य अर्थः वाच्यार्थः, लक्ष्यार्थः। अत्र वयं लक्षणद्वारा अर्थं कृतवन्तः। सामान्यः अर्थः कः, वाच्यार्थः कः? अभिधा, वाच्यार्थित अभिधा, अभिधा कः, वाच्यार्थः कः? स्थूल सूक्ष्म शरीराभिमानी, अर्थात स्थूल शरीरम, स्थूल शरीरस्य नाम गुण जाति गोत्रम। अमुकम मम नाम अस्ति, अमुकम मम कुलम अस्ति, अमुकम गोत्रम अस्ति, अमुक जाति अस्ति, अमुक वर्णः अस्ति। तथैव सूक्ष्म शरीरम अर्थात इंद्रियाणि, बुद्धि, अमुक तेजस्वी अस्मि, मंदबुद्धि अस्मि इत्यादि इंद्रियाणां धर्मः। एतद्वयं स्वीकृत्य एतयोः उपरि अस्माकं तादात्म्यम्, अभिमानम्, इत्युक्ते अहमेतदस्मि इति जीवः। जीवः एव त्वं पदस्य अर्थः अस्ति, वाच्यार्थः अस्ति। परन्तु सः एव जीवः यदा वेदान्तं शृणोति, उपनिषद् वाक्यं शृणोति, विचारं करोति, उपनिषद् वाक्यानि वदति यत् भवान् चैतन्यम् अस्ति, ईश्वरः अस्ति, अनात्मना सह स्वात्मानं भवान् जानाति इत्यस्मात् कारणात् भवान् स्वस्य स्वरूपं न स्मरति, न जानाति, अनात्मानं निष्कासयति। नाहं देहः, नाहम् इन्द्रियाणि। एवं यदा नेति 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 कृत्वा पृथक् करोति, अनन्तरं तेन विवेकेन भवान् स्वयं चैतन्य घन परमात्मा स्वयमेव भवान् अस्ति इति यदा बोधः भवति तदा तदेव भवतः आत्मस्वरूपम् अस्ति। एवं यदा आत्मस्वरूपे तिष्ठति सा स्थितिः एव समाधि स्थितिः अस्ति। अतः उपाधि विनिर्मुक्तम्, उपाधिनां निष्कासनं करोति, समाधि दशा संपन्नं, समाधि स्थितौ अस्ति, तदा शुद्ध चैतन्यं मात्रं यदा तिष्ठति सः एव अर्थः त्वं पदस्य अर्थः लक्ष्यार्थः अस्ति। लक्षणाद्वारा विरुद्धांश त्यागेन सः अर्थः भवति। तथैव सर्वज्ञत्वादि ईश्वरः तत्पदवाच्यः, सर्वज्ञः, सर्वशक्तिमान् इत्यादि तत्पदस्य अर्थः अस्ति। उपाधि शून्यम् अर्थात सर्वज्ञत्वम् इत्यादिकं सर्वं निष्कासयामः तदा शुद्ध चैतन्यं तत्पद लक्ष्यमस्ति। एवं लक्ष्यार्थम् आदाय एव जीवेश्वरयोः भेदः न तु वाच्यार्थम् आदाय संभवति इति सदा सर्वदा स्मरणीयम्। एवं चेत् अर्थः स्पष्टतया ज्ञायते। ब्रह्म चैतन्यम् आत्मा भिन्न भिन्न रूपेण यदा उच्यते तदा सर्वं भिन्नम् अस्ति इति नास्ति। तत्सर्वम् एकमेवाद्वितीयं ब्रह्म चैतन्य घन परमात्मा अस्ति। एवं शास्त्रद्वारा लक्षणाद्वारा विरुद्धांशः यः अस्ति, अस्माकं शास्त्राणि वदन्ति, अस्माकं गुरवः वदन्ति, आचार्याः वदन्ति, तदपेक्षया अनुभवे यदा भेदः अस्ति, भिन्नता अस्ति, तदा सः भेदः, सा भिन्नता दूरं गच्छति। एवमेव शास्त्राणाम् एतत् कार्यमस्ति। तेन अनुभवत्रयमपि, शास्त्रानुभवः, गुरोः अनुभवः, मम अनुभवः समानः भवति। एवम् एव अभ्यासेन ज्ञानं भवति। अतः अत्र यद् उक्तमस्ति वाक्यार्थस्य विचार्यताम्, तस्य अर्थः एषः एव अस्ति। उपनिषद् वाक्यानां विचारः करणीयः। एतत्तु अत्र किमस्ति,
साधन पंचके तु सूक्ष्मतया उक्तमस्ति। अतः अहं सूक्ष्मतया वर्णनं कृत्वा इदानीं गच्छन् अस्मि। अग्रे यदा वयं शास्त्राध्ययनं करिष्यामः, आरम्भं कुर्मः, उपनिषद अध्ययनं कुर्मः, तदा एतादृश अंशाः तत्र विशेषतया विवेचने आगच्छन्ति। तदा इतोपि अस्माकं स्पष्टता भवति। अत्र तु वाक्यार्थस्य विचार्यताम् इत्युक्ते उपनिषद्वाक्यानाम् अर्थः सम्यक् विचारणीयः भवति। अस्माकं मनसि ये केपि विपरीत भावनाः याः काः अपि विपरीत भावनाः सन्ति ताः दूरं गच्छेयुः, तथा चिन्तनं करणीयं भवति। एवं कृत्वा श्रुतिशिरः पक्षः समाश्रियताम्, अर्थात् श्रुतिः यत् वदति सः पक्षः इत्युक्ते अस्माकं जीवरूपेण अज्ञानरूपेण अज्ञानावस्थायां ये अनुभवाः सन्ति ते अनुभवाः तु सदा सर्वदा मिथ्या एव सन्ति, तेषु सत्यता नास्ति। यथा वयं मृगजलं पश्यामः, मृगया जलं तज्जलं नास्ति। कुत्रचित् मरुभूमौ यदा जलं दृश्यते तदा तेन जलेन पिपासा दूरं न गच्छति, तेन जलेन स्नानं कर्तुं न शक्यते, मुखप्रक्षालनं कर्तुं न शक्यते, तेन जलेन भूमिः अपि आर्द्रा न भवति, मिथ्या एव अस्ति। तद्वत् अस्माकम् अनात्म जगत् यत् किमपि अस्ति, व्यावहारिकतया यत् किमपि दृश्यते तद् वस्तुतः नास्ति। तस्य ज्ञानं यदा भवति तद् ज्ञानमेव अस्ति आत्म अनात्म विवेकः। एवं आत्म अनात्म विवेकेन श्रुतिः यत् वदति, वेदमन्त्राः उपनिषद्मन्त्राः यत् वदन्ति सः अर्थः अस्माभिः स्वीकरणीयः भवति। तम् अर्थं स्वीकुर्मः चेत् संसारस्य निवृत्तिः अस्ति। पुनः दुस्तर्कात् सुविरम्यताम्, कदाचित् किं भवति, अस्माकं किमपि एकं मतमस्ति, कश्चन एकः सम्प्रदायः अस्ति, अतः वयं मत अनुसारं सम्प्रदाय अनुसारं कदाचित् एकम् अर्थं स्वीकृत्य उपविशामः, तत्र सम्यक् विवेचनं न कुर्मः, वेदमन्त्राणाम् आलोडनं न कुर्मः, अतः आग्रहेण एषः एव अर्थः भवेत्, अन्यः अर्थः न शक्नोति, अन्यः अर्थः अस्ति चेत् सम्यक् नास्ति, एवं मनसि भावना अपि न भवेत्। अतः कदापि दुस्तर्कः अर्थात् वाक्यानाम् अर्थबोधार्थं तर्कः आवश्यकः, प्रमाणम् आवश्यकं, परन्तु कदापि कुतर्कः न करणीयः, दुस्तर्कस्य आवश्यकता न भवति। अतः दुस्तर्कात् सुविरम्यताम्, दुस्तर्काः न करणीयाः, वाक्यानाम् उपरि सम्यक् विचारः करणीयः, संशयः अस्ति तर्हि निष्कासनं करणीयम्। पश्यतु, आत्मसाक्षात्कारनिमित्तं केचन प्रतिबन्धाः इति उच्यन्ते। विद्यारण्यस्वामिनः तत्र पंच तेषां ग्रन्थः अस्ति, तस्मिन् ग्रन्थे ते बहु सम्यक् वर्णनं कुर्वन्ति, पञ्चषड् लक्षणानि वदन्ति। तत्र प्रतिबंधो वर्तमानो विषयासक्ति लक्षणः प्रज्ञामान्द्यं कुतर्कश्च, अर्थात विषयेषु आसक्तिः आत्मसाक्षात्कार निमित्तं प्रतिबंधः अस्ति। प्रतिबंधेषु प्रतिबंध वर्तमानं विषयासक्ति लक्षणः, अनन्तरं किमस्ति प्रज्ञामान्द्यम् अर्थात बुद्धिमन्दता, कुतर्कश्च तस्मिन् विषये वृथा कुतर्कं कुर्मः तस्मात् अपि आत्मसाक्षात्कारे बाधा आगच्छति। कदाचित् पंचदशी अध्ययन समय, पंचदश्याम् अस्ति अध्ययन समय वयं विचारं कुर्मः, अर्थः कः अस्ति, कुतर्कः न करणीयः, अर्थबोधार्थं यावन् मात्रायां तर्कः आवश्यकः करणीयः। अतः दुस्तर्कात् सुविरम्यताम्, श्रुतिमतस्तर्कोऽनुसन्धीयताम्, अर्थात श्रुतिमतः तर्कः, ये तर्काः
श्रुति अर्थं बोधयितुं सन्ति ते तर्काः स्वीकरणीयाः। अतः एतदर्थमेव भगवता वेदव्यासेन ब्रह्मसूत्राणां रचना करणीया अभवत्। ब्रह्मसूत्रेषु तथैव अस्ति, यत्र यत्र मंत्रेषु भेदः ज्ञायते तत्र बोधयति। उदाहरणं यथा एकः मंत्रः अस्ति, न मनसा न मनुते, अर्थात आत्मचिंतनं मन द्वारा कर्तुं न शक्यते, अर्थात आत्मा मनसः विषयः नास्ति। पुनः अन्या श्रुतिः वदति मनसा एव इदमाप्तव्यम्, एष आत्मा मन द्वारा एव ज्ञातुं शक्यते, अन्यः उपायः अपि नास्ति। मन द्वारा ज्ञातुं न शक्यते, मन द्वारा ज्ञातुं शक्यते, द्वयोः मध्ये विरोधः अस्ति खलु। ततः सः विरोधः वस्तुतः वास्तविकतया विरोधः नास्ति, एकमेव अर्थं बोधयितुं वदति। अर्थात आत्मा मनसः बुद्धेः विषयः नास्ति, परंतु मनः पवित्रं, बुद्धिः पवित्रा अस्ति, रागद्वेषाः न सन्ति, शुद्ध भावना अस्ति, अंतःकरणं शुद्धमस्ति, मालिन्यं नास्ति। तर्हि तस्मिन् शुद्धान्तःकरणे मनसि बुद्धौ एतस्मिन् विषये विचारं कृत्वा एतं विषयम् अवगन्तुं शक्नुमः, आत्मसाक्षात्कारं कर्तुं शक्नुमः। अन्यथा ब्रह्माकार वृत्तिं विना आत्मसाक्षात्कारः नास्ति। ब्रह्माकार वृत्तिः तु अंतःकरणस्य वृत्तिः एव अस्ति। अंतःकरणं विना ब्रह्माकार वृत्तिः अपि भवितुं नार्हति, तर्हि आत्मसाक्षात्कारः कथं भवितुम् अर्हति। एवं द्वयोः मध्ये सः अर्थः अस्माभिः ज्ञातव्यः भवति। तस्य ज्ञानं तदेव अस्ति श्रुतिमतः तर्कः, तेषां तर्काणाम् अनुसन्धानम्। एवं निरन्तरम् उपविश्य ब्रह्मास्मीति विभाव्यताम्। अहं ब्रह्मास्मि। यदा यदा विचारः आगच्छति अहम् अमुकः, तदा चिन्तनीयम् अमुकः इति देहस्य नाम अस्ति। अहं तु सर्वदेह विनिर्मुक्तः अस्मि। स्थूलदेहः सूक्ष्मदेहः अहं नास्मि, इंद्रियाणि अहं नास्मि, मनः अहं नास्मि। एवं सदा सर्वदा नेति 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 इति भावनया अस्माकं स्वरूपे एव अस्माकं स्थितिः यथा भवेत् तथा चिन्तनं करणीयम्। ब्रह्मास्मि इति विभाव्यताम्, तच्चिन्तनं करणीयं सततं। तदेव अस्ति निदिध्यासनं मननं चिन्तनम् इति उच्यते। एवं चेत् अहः अहः गर्वः परित्यज्यताम्। अर्थात ब्राह्मणोऽहम्, अहं तु विद्वान्, अहम् इंजीनियर, अहं डॉक्टर, अहं धनी अस्मि, अहं बुद्धिमान् अस्मि, अहं सम्यक् वक्ता अस्मि, प्रोफेसर अस्मि, अमुकः अमुकः इत्यादि रीत्या चिन्तनम् इति अहंकारः अस्ति, गर्वः। अतः सदा सर्वदा अहं डॉक्टर न, अहं ब्रह्मास्मि। डॉक्टर तो उपाधि निमित्तमस्ति, उपाधि द्वारा डॉक्टर इति उच्यते। अहं ब्रह्मास्मि। सदा सर्वदा चैतन्य घन स्वरूपस्य स्मरणं करणीयम्। एवं करोति चेत् किमुच्यते, प्रतिदिनम् अहर्निशं गर्वः अहंकारस्य, इत्युक्ते अस्माकम् उपाधि अहंकारः अस्ति तस्य त्यागः करणीयः अस्ति। गर्वः परित्यज्यताम्। देहे अहं मतिरुच्यताम्। अस्माकं देहे अहं मति अस्ति। अहम् इत्युक्ते अहम् अमुकः, भवान् कः, अहं सावित्री, भवती का, अहं लक्ष्मी, भवान् कः, अहं रमेशः, भवान् कः, अहं स्वामी, भवान् कः, अहं पुरुषः, भवती का, अहं महिला, अहं वैद्या। भिन्न भिन्न रूपेण यत् किमपि कथनमस्ति, परिचयः अस्ति, सः परिचयः आत्मनः वस्तुतः परिचयः नास्ति, देहस्य परिचयः अस्ति। अतः देहे अहं गौरः, अहं बुद्धिमान्, मम बुद्धिः नास्ति इत्यादि रीत्या यत्किमपि चिन्तनमस्ति तच्चिन्तनं निष्कासनीयम्। अनन्तरं बुधजनैः वादः परित्यज्यताम्।
यः कश्चन विद्वान् अस्ति तेन सह वादः न करणीयः, वेदांत चर्चा करणीया। यत् जानाति तस्मिन् विषये संशयः अस्ति चेत् प्रष्टव्यम्, परन्तु कदापि वादविवादः न करणीयः, तेषां संगः करणीयः इति एवं कृत्वा 24 लक्षणानि साधनायाः, अर्थात् साधनानि अत्र दर्शितानि सन्ति। अग्रिम ये सन्ति तानि वयम् अग्रिम सप्ताहे तेषां चिन्तनं करिष्यामः। इदानीं समापनं कुर्मः। कोऽपि प्रश्नं प्रष्टुम् इच्छति चेत् प्रष्टुं शक्नोति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। केनापि प्रष्टव्यं चेत् प्रष्टुं शक्यते।